चतुःपञ्चाशः सर्गः सर्गं 54 लङ्कादहनम्। वीक्षमाणस्ततो लङ्कां कपिः कृतमनोरथः वर्धमानसमोत्साहः कार्यशेषमचिन्तयत्। किन्नु खल्ववसिष्ठं मे कर्तव्यमिह साम्प्रतं यदेषां रक्षसां भूयः सन्तापजननं भवेत्। वनं तावत् प्रमथितं प्रकृष्टा राक्षसाः ताः बलैकदेशः क्षपितः शेषं दुर्गविनाशनं। दुर्गे विनाशिते कर्म भवेत् सुखपरिश्रमम् अल्पयत्नेन कार्येऽस्मिन् मम स्यात् सफलश्रमः। यो ह्ययं मम लाङ्गूले दीप्यते हव्यवाहनः अस्य सन्तर्पणं न्याय्यं कर्तुमेभिर्गृहोत्तमैः। ततः प्रदीप्तलाङ्गूलः सविद्युदिवतो यदः भवनाग्रेषु लङ्काया विचचार महाकपिः। गृहात् गृहं राक्षसानाम् उद्यानानि च वानरः वीक्षमाणो ह्यसन्त्रस्तः प्रासादांश्च चचारसः। अवप्लुत्य महावेगः प्रहस्तस्य निवेशनम् अग्निं तत्र स निक्षिप्य श्वसनेन समो बली। ततोऽन्यत्पुप्लुवे वेश्म महापार्श्वस्य वीर्यवान् मुमोच हनुमानग्निं कालानलशिखोपमं। वज्रदंष्ट्रस्य च तथा पुप्लुवे स महाकपिः शुकस्य च महातेजाः सारणस्य च धीमतः। तथा चेन्द्रजितो वेश्म ददाह हरियूतपः जम्बुमाले सुमालेश्च ददाह भवनं ततः। रश्मिकेतोश्च भवनं सूर्यशत्रोस्तथैव च ह्रस्वकर्णस्य दंष्ट्रस्य रोमशस्य च रक्षसः। युद्धोन्मत्तस्य मत्तस्य ध्वजग्रीवस्य रक्षसः विद्युज्जिह्वस्य घोरस्य तथा हस्तिमुखस्य च करालस्य पिशाचस्य शोणिताक्षस्य चैव हि कुम्भकर्णस्य भवनं मकराक्षस्य चैव हि यज्ञशत्रोश्च भवनं ब्रह्मशत्रोस्तथैव च नरान्तकस्य कुम्भस्य निकुम्भस्य दुरात्मनः। वर्जयित्वा महातेजा विभीषणगृहं प्रति क्रममाणः क्रमेणैव ददाह हरिपुङ्गवः। तेषु तेषु महार्हेषु भवनेषु महायशाः गृहेष्वृद्धिमतां वृद्धिं ददाह स महाकपिः। सर्वेषां समतिक्रम्य राक्षसेन्द्रस्य वीर्यवान् आससादाथ लक्ष्मीवान् रावणस्य निवेशनं। ततस्तस्मिन् गृहे मुख्ये नानारत्नविभूषिते मेरुमन्दरसङ्काशे सर्वमङ्गलशोभिते प्रदीप्तमग्निमुत्सृज्य लाङ्गूलाग्रे प्रतिष्ठितं। ननाद हनुमान् वीरो युगान्तजलदो यथा श्वसनेन च संयोगात् अतिवेगो महाबलः। कालाग्निरिव जज्ज्वाल प्रावर्धत हुताशनः प्रदीप्तमग्निं पवनः तेषु वेश्मस्वचारयत्। अभूच्छ्वसन संयोगात् अतिवेगो हुताशनः। तानि काञ्चन जालानि मुक्तामणिमयानि च भवनान्यवशीर्यन्त रत्नवन्ति महान्ति च। तानि भग्नविमानानि निपेतुर्वसुधातले भवनानीव सिद्धानाम् अम्बरात् पुण्यसंशये। सञ्जज्ञे तु मूलः शब्दो राक्षसानां प्रधावतां स्वगृहस्य परित्राणे भग्नोत्साहोर्जितश्रियां। नूनमेषोऽग्निरायातः कपिरूपेण इति क्रन्दन्त्यः सहसापेतुः स्तनन्धयधरा स्त्रियः। काश्चिदग्निपरीतेभ्यो हर्मेभ्यो मुक्तमूर्धजाः पतन्त्यो रेजिरेभ्रेभ्यः सौधामिन्यैवाम्बरात्। वज्रविद्रुमवैडूर्य मुक्ता रजतसंहितान् विचित्रान् भवनान् धातून् स्यन्दमानान् ददर्शसः। नाग्निस्तृप्यति काष्ठानां तृणानां हरियूतपः नाग्निर्नापि विषस्थानां राक्षसानां वसुन्धरा। क्वचित् किंशुकसङ्काशाः क्वचिच्छाल्मलिसन्निभाः क्वचित् कुङ्कुमसङ्काशाः शिखावह्नेश्च काशिरे। हनूमता वेगवता
वानरेण महात्मना लङ्कापुरं प्रदग्धं तत् रुद्रेण त्रिपुरं यथा ततस्तु लङ्कापुरपर्वताग्रे समुत्थितो भीमपराक्रमोऽग्निः प्रसार्य चूडावलयं प्रदीप्तो हनुमता वेगवता विसृष्टः युगान्तकालानलतुल्यवेगः समारुतोऽग्निर्ववृधे दिवि स्पृक् विधूमरश्मिर्भवनेषु सक्तो रक्षशरीराज्यसमर्पिताचिः आदित्यकोटिसदृशः सुतेजा लङ्कां समस्तां परिवार्य तिष्ठन् शब्दैरनेकैरशनिप्ररूढैः भिन्दन्निवाण्डं प्रबभौ महाग्निः तत्राम्बरादग्निरतिप्रवृद्धो वृक्षप्रभः किं शुकपुष्पचूडः निर्वाणधूमाकुलराजयश्च नीलोत्पलाभाः प्रचकासिरेभ्राः वज्रीमहेन्द्रस्त्रिदशेश्वरो वा साक्षात् यमो वा वरुणो निलो वा रुद्रोऽग्निरार्को धनदश्च सोमो न वानरोऽयं स्वयमेव कालः किं ब्रह्मणः सर्वपितामहस्य सर्वस्य धातुश्चतुराननस्य इहागतो वानररूपधारी रक्षोपसंहारकरः प्रकोपः किं वैष्णवं वा कपिरूपमेत्य रक्षो विनाशाय परं सुतेजः अनन्तमव्यक्तमचिन्त्यमेकं स्वमायया साम्प्रतमागतं वा इत्येवमोचुर्बहवो विशिष्टा रक्षो गणास्तत्र समेत्य सर्वे सप्राणिसङ्घां सगृहां सवृक्षां दग्धां पुरीं धां सहसा समीक्ष्य ततस्तु लङ्का सहसा प्रदग्धा स राक्षसा शाश्वरता स नागा स पक्षिसङ्घा समृगा सवृक्षा रुरोददीना तुमुलं सशब्दम् हा तात हा पुत्रक कान्तमित्र हा जीवितं भोगयुतं सुपुण्यं रक्षोभिरेवं बहुधा ब्रुवद्भिः शब्दः कृतो घोरतरसु भीमः हुताशनज्वालसमावृता सा हतप्रवीरा परिवृत्तयोधा हनुमतः क्रोधबलाभिभूता बभूव शापोपहतेव लङ्का स सम्भ्रमत्रस्तविषण्ण राक्षसा समुज्ज्वलज्वालहुताशनाङ्कितां ददर्श लङ्कां हनुमान् महामनाः स्वयम्भुकोपोपहतामिवावनिम् भङ्क्त्वा वनं पादपरत्नसङ्कुलं हत्वा तु रक्षांसि महाति संयुगे दग्ध्वा पुरीं तां गृहरत्नमालिनीं तस्थौ हनुमान् पवनात्मजः कपिः स राक्षसांस्तान् सुबहुंश्च हत्वा वनं च भङ्क्त्वा बहुपादपं तत् विसृज्य रक्षो भवनेषु चाग्निं जगाम रामं मनसा महात्मा ततस्तु तं वानरवीरमुख्यं महाबलं मारुततुल्यवेगं महामतिं वायुसुतं वरिष्ठं प्रतुष्टुवुर्देवगणाश्च सर्वे भङ्क्त्वा वनं महातेजा हत्वा रक्षांसि संयुगे दग्ध्वा लङ्कापुरीं रम्यां रराजस महाकपिः तत्र देवास गन्धर्वाः सिद्धाश्च परमर्षयः दृष्ट्वा लङ्कां प्रदग्धां तां विस्मयं परमङ्गताः तं दृष्ट्वा वानरश्रेष्ठं हनुमन्तं महाकपिं कालाग्निरिति सञ्चिन्त्य सर्वभूतानि तत्र सुः देवाश्च सर्वे मुनिपुङ्गवाश्च गन्धर्वविद्याधरनागयक्षाः भूतानि सर्वाणि महान्ति तत्र जग्मुः परां प्रीतिमतुल्यरूपाम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 54 सर्गः।